ॐ गणानां त्वा गणपतिगुं भवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसाधनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्रयवतु श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ओङ्कारमन्त्रसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओङ्काराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढनकाराय नमो नमः। ॐ भूर्भुवः स्वः ॐ नमस्ते रुद्रमन्यव उतोतैषवे नमः। नमस्ते अस्तु धन्वणे बाहुभ्यामुतते नमः। यात ईशस्य पतमा शिवं बभूवते धनुः शिवाशरव्यायात बतयानो रुद्रमृडया। ॐ नमो भगवते रुद्राय नम ॐ पूर्वाङ्गरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः। ॐ भूर्भुवः स्वः ॐ निधनपतये नमः। निधनपतान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। शर्वाय नमः। शर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतत्सोमस्य सूर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रं पवित्रम्। ॐ नमो भगवते रुद्राय मम ॐ दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिकाराय नमो नमः। ॐ भूर्भुवः स्वः ॐ सिं अपैतु मृत्युरमृतन्न आगन्वैवस्वतो नो अभयं कृणोतु पर्णं वनस्पतेरिवाविनश्यतागुं रयिः सचतान्नस्य चीपतिः। ॐ नमो भगवते रुद्राय सिं ॐ पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः। ॐ भूर्भुवः स्वः ॐ वां प्राणानां ग्रन्थिरचिर्द्रोमा विशान्तकः तेनान्नेनाप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ नमो भगवते रुद्राय वां ॐ उत्तराङ्गरुद्राय नमः। यत्र कुत्रस्थितं देवं सर्वव्यापिनमीश्वरं यल्लिङ्गं पूजये नित्यं यकाराय नमो नमः। ॐ भूर्भुवः स्वः ॐ यं यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। ॐ नमो भगवते रुद्राय यं ॐ ऊर्ध्वाङ्गरुद्राय नमः। ॐ भूर्भुवः स्वः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात्। संवर्ताग्नितटिप्रदीप्तकनकप्रस्पर्धितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अद्देन्दुद्दितिलोलपिङ्गलजटाभारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं सूरिणः। ॐ नमो भगवते रुद्राय नम ॐ पूर्वमुखाय नमः। ॐ भूर्भुवः स्वः ॐ अघोरेभ्योदघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। कालाभ्रभ्रभराञ्जनद्युतिनिभं यावृत्तपिङ्गे क्षणं कर्णोद्भासितभोगिमस्तकमणिप्रोद्गीर्णदं श्राङ्कुरं सर्पप्रोतकपालसुक्तिसकलौ याकीर्णसच्चेखरं
वन्दे दक्षिणमीश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखम् ॐ नमो भगवते रुद्राय मम ॐ दक्षिणमुखाय नमः ॐ भूर्भुवस्सुवः ॐ श्रीं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्व मां भवोद्भवाय नमः प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरफेनप्रभं भस्माभ्यक्तमनङ्गदेहदहनज्वालावलीलोचनं ब्रह्मेन्द्रादिमरुद्गणैस्तुतिपदैरभ्यच्युतं योगिभिः ब्रह्मेन्द्रादिमरुद्गणैस्तुतिपदैरभ्यच्युतं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम् ॐ नमो भगवते रुद्राय सिं ॐ पश्चिममुखाय नमः ॐ भूर्भुवस्सुवः ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः गौरं कुङ्कुमपङ्किलं सुतिलकं यापाण्डुगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणलसः संसक्तकर्णोत्पलं स्निग्धं बिम्बफलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम् ॐ नमो भगवते रुद्राय वाम ॐ उत्तरमुखाय नमः ॐ भूर्भुवस्सुवः ॐ यं ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो व्यक्ताव्यक्तगुणेतरं परतरं शत्रुं सतत्वात्मकं तस्मादुत्तमतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चममीश्वरस्य वदनं खव्यापि तेजोमयम् ॐ नमो भगवते रुद्राय यं ॐ ऊर्ध्वमुखाय नमः पूर्वे पशुपतिः पातु दक्षिणे पातु शङ्करः पश्चिमे पातु विश्वेशो नीलकण्ठस्तदोत्तरे ऐशान्यां पातु मां सर्वाह्याग्नेयां पार्वतीपतिः नैऋत्यां पातु मां रुद्रो वायव्यान्नीललोहितः ऊर्ध्वे त्रिलोचनः पातु अधरायां महेश्वरः एताभ्यो दशदिग्भ्यस्तु सर्वतः पातु शङ्करः नारुद्रो रुद्रमर्चयेतु न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं व्याख्यास्यामः या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिशाकसीः शिखायै नमः अस्मिन्महत्यर्णवेऽन्तरिक्षे भवा अधि अस्मिन्महत्यर्णवेऽन्तरिक्षे भवा अधि तेषागुं सहस्रयोजने वदन्वानि तन्मसि शिरसे नमः सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वदन्वानि तन्मसि ललाटाय नमः आगुंसस्सुषिषद्वसुरन्तरिक्षसद्दोता वेदिशदतिर्धिरो न सतो नुषद्वरसदृतसब्जोमसदब्जा गोजारुतजा अद्रिजारुतं बृहतो भ्रुवोर्मध्याय नमः त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतातु नेत्राभ्यां नमः नमस्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च कर्णाभ्यां नमः मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते नासिकाभ्यां नमः अवतत्यदनुस्त्वगुं सहस्राक्षशतेषुधे निशीर्यशल्याणां मुखाशिवो नः सुमना भव मुखाय नमः नीलग्रीवासिति कण्ठाः सर्वा अधः क्षमाचराः तेषागुं सहस्रयोजने वदन्वानि तन्मसि कण्ठाय नमः नीलग्रीवासिति कण्ठादिवगुं रुद्रा उपसृताः
तेषागुं सहस्रयोजने वदन्वानि तन्मसि उपकण्ठाय नमः नमस्ते अस्त्वायुधाय नातताय दृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वणे बाहुभ्यां नमः या ते हेतिर्मीदुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा उपबाहुभ्यां नमः परिनो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामगवध्यस्तनुष्वमीर्वस्तोकायतनयाय मृडया मणिबन्धाभ्या नमः एतेर्धानि प्रचरन्तु सुखावन्तो निषङ्गिनः तेषागुं सहस्रयोजने वधन्वानि तन्मसि अस्ताभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः अङ्गुष्ठाभ्या नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः तज्जनेभ्यां नमः अघोरेभ्योऽधघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः मध्यमाभ्यां नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रप्रचोदयात् अनामिकाभ्यां नमः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो कनिष्ठिकाभ्यां नमः नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतय उमापतये पशुपतये नमो नमः करतलकरपृष्ठाभ्यां नमः नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्यो हृदकारेभ्यश्च वो नमः कक्षाभ्यां नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमः पार्श्वाभ्यां नमः विज्यं धनुक्कबद्धिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आबुरस्य निषङ्गतिः जठराय नमः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातपतिरेक आसीत् सदाधारपृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेम नाभ्यै नमः मेरुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि खट्यै नमः ये भूतानामधिपतयो विसिकाशक्कबद्धिनः तेषागुं सहस्रयोजने वदन्वानि तन्मसि गुह्याय नमः ये अन्नेषु विद्यन्ति पात्रेषु विवतो जनान् तेषागुं सहस्रयोजने वदन्वानि तन्मसि अण्डाभ्यां नमः सशिराजातवेदा अक्षरं परमं पदं वेदानागुं शिरवुत्तमं जातवेदसे शिरसि माता ब्रह्मभूर्भुवस्सुवरो अपानाय नमः मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधेप्यतरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः ऊरुभ्यां नमः येष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो तिह्यवतधन्वापि नाकहस्तकृत्यवासा जानुभ्यां नमः सगुं सृष्टसि सोमपा बाहुषद्योर्ध्वधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपवादमानः जङ्घाभ्यां नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यतो सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु गुल्पाभ्यां नमः ये पथां पतिरक्षय ऐलवृदा युयुधः तेषागुं सहस्रयोजने वदन्वानि तन्मसि पादाभ्यां नमः अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषकु अहेगुश्च सर्वान् जम्बयन् सर्वाश्च यातु धान्यः कवचाय नमः नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च उपकवचाय नमः
नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः तृतीयनेत्राय नमः प्रमुञ्च धन्वनस्त्वमुभयोरात्रियोज्यां याश्च ते हस्तैषवपराता भगवो वप अस्त्राय फटो ययेतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्तिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि इति दिग्बन्धः। ओं नमो भगवते रुद्रायेति नमस्कारान्यसेतु। ओं मूर्ध्न्यै नमः नं नासिकायै नमः मों ललाटाय नमः भं मुखाय नमः गं कण्ठाय नमः वं हृदयाय नमः तें दक्षिणहस्ताय नमः रुं वामहस्ताय नमः द्रां नाभ्यै नमः यं पादाभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्व मां भवोद्भवाय नमः पादाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ऊरुभ्यां नमः अघोरेभ्योऽधघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः हृदयाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् मुखाय नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो मूर्ध्न्यै नमः। अस्य श्रीहंसगायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमात्मा देवता अव्यक्तगायत्री छन्दः हंसगायत्री प्रसादसिद्ध्यर्थे हंसगायत्री जपे विनियोगः। हंसाम् अङ्गुष्ठाभ्यां नमः हंसीं तर्जनीभ्यां नमः हंसों मध्यमाभ्यां नमः हंसैम् अनामिकाभ्यां नमः हंसौं कनिष्ठिकाभ्यां नमः हंसः करतलकरपृष्ठाभ्यां नमः हंसां हृदयाय नमः हंसीं शिरसे स्वाहा हंसों शिखायै वषटो हंसैं कवचाय हुं हंसौं नेत्रत्रयाय वौषटो हंसः अस्त्राय पटो ॐ भूर्भुवः स्वरोमिति दिग्बन्धः। गमागमस्तं गमनादिशून्यं चिद्रूपदीपं तिमिरापहारं पश्यामि ते सर्वजनान्तरस्तं नमामि हंसं परमात्मरूपं देहो देवालयप्रोक्तो जीवो देवः सनातनः त्यजेदज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत् हंस हंस परमहंसः सोऽहं हंसः सोऽहं हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् हंस हंसेति यो ब्रूयादहंसो नाम सदाशिवः एवं न्यासविधिं कृत्वा ततः सम्पुटमारभेत्। ॐ भूर्भुवः स्वः ॐ त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सोरमिन्द्रम् उवेणुचक्रं पुरोहूतमिन्द्रग्स्वस्ति नो मघवादात्विन्द्रः। ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे इन्द्राय नमः ॐ भूर्भुवः स्वः ॐ नं त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयासि यजिष्ठो वह्नितमस्सो सुशानो विश्वाद्वेषागुंसि प्रमुद्यस्मतो। ॐ नमो भगवते रुद्राय ॐ आग्नेयदिग्भागे अग्नये नमः ॐ भूर्भुवः स्वः ॐ सुगन्नः पन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषा यजामा। ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे यमाय नमः ॐ भूर्भुवः स्वः ॐ भं असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषीं
अन्यमस्मदिच्च सातयित्या नमो देवि निरृते तुभ्यमस्तु। ॐ नमो भगवते रुद्राय भं ॐ निरृतदिग्भागे निरृतये नमः। ॐ भूर्भुवस्सुवः ॐ गं तत्त्वायामि ब्रह्मणा वन्दमानस्तदा शास्ते यजमानो हविद्भिः अहेडमानो वरुणेह बोधृशगुं समान आयुप्रमोषीः। ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे वरुणाय नमः। ॐ भूर्भुवस्सुवः ॐ वं आनो नियद्भिस्सतिनीभिरध्वरं सहस्रिणीभिरुपयाहि यज्ञं वायो अस्मिन् हविषिमादयस्व यूयं पात स्वस्तिभिः सदा नः। ॐ नमो भगवते रुद्राय वं ॐ वायवदिग्भागे वायवे नमः। ॐ भूर्भुवस्सुवः ॐ ते वयगुं सोमौ व्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो असीमहि इन्द्राणी देवी सुभगा सुपत्नी। ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे कुबेराय नमः। ॐ भूर्भुवस्सुवः ॐ रुं तमीश आनञ्जगतस्तस्तु षष्पतिं धियञ्जन्ममवसे होमये वयं पूषाणो यदा वेदसामसद्वृधे रक्षितापायुरदब्धस्वस्तये रक्षितापायुरदब्धस्वस्तये। ॐ नमो भगवते रुद्राय रुं ॐ ईशानदिग्भागे ईशानाय नमः। ॐ भूर्भुवस्सुवः ॐ द्रां अस्मे रुद्रामेहना पर्वतासो वृत्रहत्यै बरहूतौ सजोषाः यस्यं सते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः। ॐ नमो भगवते रुद्राय द्रां ॐ ऊर्ध्वदिग्भागे आकाशाय नमः। ॐ भूर्भुवस्सुवः ॐ यं स्योना पृथिवीभवान् वृक्षरा निवेशनी यच्चानः शर्मसप्रदाः। ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पृथिव्यै नमः। ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सूरमिन्द्रम् उवेणुचक्रं पुरोहोतमिन्द्रग्स्वस्ति नो मघवादात्विन्द्रः। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे ललाटस्थाने इन्द्राय नमः। ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयासि श्रेष्ठाः यजिष्ठो वर्णितमस्सो सुशानो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मतो। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय ॐ आग्नेयदिग्भागे नेत्रस्थाने अग्नये नमः। ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। सुगन्नपन्थामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषा यजामा। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे कर्णस्थाने यमाय नमः। ॐ भूर्भुवस्सुवः ॐ भं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषीम् अन्यमस्मदिच्च सातयित्या नमो देवि निरृते तुभ्यमस्तु। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय
भं ॐ निरृतदिग्भागे मुखस्थाने निरृतये नमः। ॐ भूर्भुवः स्वः ॐ गं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविद्भिः अहेडमानो वरुणेह बोदृशगुं समान आयुप्रमोषीः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे बाहुस्थाने वरुणाय नमः। ॐ भूर्भुवः स्वः ॐ वं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च आनो नियद्भिस्यतनेभिरध्वरं सहस्रणीभिरुपयाहि यज्ञं वायो अस्मिन् हविषिमादयस्व योऽयं पादस्वस्तिभिः सदा नः। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय वं ॐ वायवदिग्भागे नासिकास्थाने वायवे नमः। ॐ भूर्भुवः स्वः ॐ ते नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च वयगुं सोमौ व्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो अशीमहि इन्द्राणी देवी सुभगा सुपत्नी नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ते ॐ उत्तरदिग्भागे जठरस्थाने कुबेराय नमः। ॐ भूर्भुवः स्वः ॐ ऋं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तमीश आनञ्जगतस्तस्तु षष्पतिं धियञ्जिन्वमवसे होमये वयं पोषाणो यथा वेदसामसद्वृधे रक्षिता पौरदब्धस्वस्तये नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ ईशान्यदिग्भागेनाभिस्थाने ईशानाय नमः। ॐ भूर्भुवः स्वः ॐ द्रां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अस्मे रुद्रामेहना पर्वतासो वुत्रहत्ये बरहूतौ शजोषाः यः संसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय द्रां ॐ ऊर्ध्वदिग्भागे मूर्धस्थाने आकाशाय नमः। ॐ भूर्भुवः स्वः ॐ यं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च स्योना पृथिवी भवान् वृक्षरा निवेशनीं यच्चानः शर्मसप्रदाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पादयोस्थाने पृथिव्यै नमः। ॐ भूर्भुवः स्वः ॐ अं विभूरसि प्रवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिपुर्हि माहि गुंसीः। ॐ नमो भगवते रुद्राय ॐ भूर्भुवः स्वरों शिखास्थाने रुद्राय नमः। ॐ भूर्भुवः स्वः ॐ आं वह्निरसि हव्यवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिपुर्हि माहि गुंसीः। ॐ नमो भगवते रुद्राय ॐ भूर्भुवः स्वरों शिरसि स्थाने रुद्राय नमः। ॐ भूर्भुवः स्वः ॐ इं स्वात्रोषि प्रसेता रौद्रेणानीकेन पाहि मा आग्ने पिपुर्हि माहि गुंसीः। ॐ नमो भगवते रुद्राय इं ॐ भूर्भुवः स्वरों मूर्ध्निस्थाने रुद्राय नमः। ॐ भूर्भुवः स्वः ॐ ईं तुधोषि विश्ववेदा रौद्रेणानीकेन पाहि मा आग्ने पिप्रुहि माहि गुंसीः। ॐ नमो भगवते रुद्राय
ऐं ॐ भूर्भुवस्सुवरों ललाटस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ उसिगसि कविरौद्रेणानीकेन पाहि मा आग्ने पिपृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों नेत्रयोस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अङ्गारिरसि बम्बारि रौद्रेणानीकेन पाहि मा आग्ने पिपृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों कर्णयोस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ रुम् अवस्युरसितुवस्वान् रौद्रेणानीकेन पाहि मा आग्ने पिपृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों मुखस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ रूं स्यन्ध्योरसिमार्जालीयो रौद्रेणानीकेन पाहि मा आग्ने पिपृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों कण्ठस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ नृं सम्राडशकृशानो रौद्रेणानीकेन पाहि मा आग्ने पिपृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों बाह्वोस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ नृं परिषद्योऽसि पवमानो रौद्रेणानीकेन पाहि मा आग्ने पिपृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों हृदयस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऐं प्रतक्वासि नभस्वा रौद्रेणानीकेन पाहि मा आग्ने पिपृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों नाभिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऐं असंवृष्टोऽसि हव्यसूदो रौद्रेणानीकेन पाहि मा आग्ने पिपृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ऐं ॐ भूर्भुवस्सुवरों कटिस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ वृतधामासि सुमज्ज्योति रौद्रेणानीकेन पाहि मा आग्ने पिपृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों ऊरुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ब्रह्मज्योतिरसितुवद्धामा रौद्रेणानीकेन पाहि मा आग्ने पिपृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों जानुस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अजो अस्येकपात् रौद्रेणानीकेन पाहि मा आग्ने पिपृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों जङ्घास्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अहिरसि बुध्नयो रौद्रेणानीकेन पाहि मा आग्ने पिपृहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों पादयोस्थाने रुद्राय नमः त्वगस्तिगतैः सर्वपापैः प्रमुच्यते सर्वभूतेष्वपराजितो भवति ततो भूतप्रेतपिशाचबद्धब्रह्मराक्षसयक्षयमदूतशाकिनी डाकिनी अग्निसर्पस्वापदशत्रुतस्करज्वराद्युपद्रवजोपघाताः सर्वे ज्वलन्तं पश्यन्तु मां रक्षन्तु यजमानं रक्षन्तु सर्वान् महाजनान् रक्षन्तु मनो ज्योतिर्जुषदामाज्यं विच्छिन्नै यज्ञगुं समिमं ददातु बृहस्पतिस्तनितामिमन्नो विश्वे देवा इह मादयन्तां गुह्याय नमः अवोदिग्निः समिधा जनानां प्रतिधेनुमिवायति मुषासं यह्वा इव प्रभयामुज्जिहाना प्रवानवस्यस्त्रते नाकमच्च नाभ्यै नमः अग्निर्मूर्धादिवः ककुत्पतिपृथिव्या अयम् अपागुं रेतागुं सिजिन्वति हृदयाय नमः मूर्धानन्दिवो अरतिं पृथिव्या वै ईश्वानरमृताय जातमग्निं कविगुं सम्राजमतिथिं जनानामासन्नापात्रं जनयन्त देवाः कण्ठाय नमः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम्
पुरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः मुखाय नमः जातवेद यदि वा पावकोऽसि वैश्वानरो यदि वा वैद्युतोऽसि सम्प्रजाभ्यो यजमानाय लोकम् ऊर्जं पुष्ट्यं दददभ्यावुर्स्वा शिरसे नमः ब्रह्मात्मन् वद सृजत तदकामयत समात्मना पद्येति आत्मन्नात्मन्यत्यामन्त्रयत तस्मै दशमगुंहूतप्रत्यशृणोतु सदशहूतो भवतु दशहूतो ह वै नामैषः तं वा एतं दशहूतगुं सन्तं दशहूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयत तस्मै सप्तमगुंहूतप्रत्यशृणोतु स सप्तहूतो भवतु सप्तहूतो ह वै नामैषः तं वा एतगुं सप्तहूतगुं सन्तं सप्तहूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयत तस्मै षष्ठगुंहूतप्रत्यशृणोतु स षड्ढूतो भवतु षड्ढूतो ह वै नामैषः तं वा एतगुं षड्ढूतगुं सन्तं षड्ढूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयत तस्मै पञ्चमगुंहूतप्रत्यशृणोतु स पञ्चहूतो भवतु पञ्चहूतो ह वै नामैषः तं वा एतं पञ्चहूतगुं सन्तं पञ्चहूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्यत्यामन्त्रयत तस्मै चतुर्दगुंहूतप्रत्यशृणोतु स चतुर्हूतो भवतु चतुर्हूतो ह वै नामैषः तं वा एतं चतुर्हूतगुं सन्तं चतुर्हूतेत्याचक्षते परोक्षेण परोक्षप्रियाय वहि देवाः तमब्रवीतु त्वं वै मे नेदिष्टगुंहूतप्रत्यस्रौषीः त्वयैनानाख्यातार इति तस्मानुहैनागुश्चतुर्हूतार इत्याचक्षते तस्माशुश्रूषपुत्रानागं हृदतमः नेदिष्टो हृद्यतमः नेदिष्टो ब्रह्मणो भवति य एवं वेद आत्मने नमः येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्त्रायते सप्तहूता तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यः संमितमनुसयन्ति प्राणिनस्तन्मे मनस्सिव सङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कुर्वन्ति विदधेषु धीराः यदपूर्वै यक्षमन्तः प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो हृदयश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नऋते किञ्चन कर्म क्रियते तन्मे मनस्सिव सङ्कल्पमस्तु शुशारदिरस्वानि वयन्मनुष्यान्ने नीयतेभिः इव हृत्प्रतिष्ठन् यदजिरञ्जिविष्टं तन्मे मनस्सिव सङ्कल्पमस्तु यस्मिन् वृषः सामयजोगंसि यस्मिन् प्रतिष्ठारदनाभाविवाराः यस्मिग्गश्चित्तगुं सर्वमूतं प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु यदत्र षष्ठं त्रिशतगुं सुवीरैर्यज्ञस्य गुह्यन्नवनावमाय्यं दश पञ्चत्रिगुंशतैयत्परञ्च तन्मे मनस्सिव सङ्कल्पमस्तु यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनस्सिव सङ्कल्पमस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनस्सिव सङ्कल्पमस्तु येन द्यौ पृथिवी चान्तरिक्षं च ये पर्वता प्रदिशो दिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनस्सिव सङ्कल्पमस्तु ये मनोहृदये च देवा ये दिव्या आपो ये सूर्यरश्मिः
ते श्रोत्रे चक्षुषी सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यं च प्रमेयं च व्यक्ताव्यक्तपरं च यत् सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु एकादशशतं च सहस्रं च युतं च नियुतं च प्रयुतं चाद्भुतं च यद्भुतं च तन्मे मनः शिवसङ्कल्पमस्तु ये पञ्चादशशतगुं सहस्रमयुतं यद्बुधं च ते अग्निसित्तेष्टकास्तगुं शरीरं तन्मे मनः शिवसङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु यस्त्यैतं धीरा पुनन्ति कवयो ब्रह्माणमेतं त्वा वृणुतमिन्दुं स्थावरं जङ्गमं द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव यत्पराश्चैव यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरो ब्रह्म तत्परात् परतो हरिः तत्परात् परतो देशस्तन्मे मनः शिवसङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुः सामादर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रयतः प्रणवः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रयतप्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते एह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोविर्जुष्टन्दनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृता तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरावासं हिमवद्गिरिकन्यकां नीलकण्ठं त्रिनेत्रं च तन्मे मनः शिवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तवुत विस्पतस्पात् सम्बाहुभ्यान्नमति सम्पतत्रैर्द्या वा पृथिवी जनयन् देव एकस्तन्मे मनः शिवसङ्कल्पमस्तु चतुरो वेदानधीयेत सर्वशास्त्रमयं विदुः इतिहासपुराणान् तन्मे मनः शिवसङ्कल्पमस्तु मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधेर्हविष्मन्तो नमसा विदेमते तन्मे मनः शिवसङ्कल्पमस्तु मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधेप्यतरं मोतमातरं प्रिया मानस्तनुवो रुद्ररीरिषस्तन्मे मनः शिवसङ्कल्पमस्तु ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनः शिवसङ्कल्पमस्तु कद्रुद्राय प्रचेतसे मेरुष्टमाय तव्यसे ओचेमचन्तमगुं हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरसो वेन आवह सबुद्निया उपमा अस्य विष्टाः सतश्च योनिमसतश्च विवस्तन्मे मनः शिवसङ्कल्पमस्तु यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विदेम तन्मे मनः शिवसङ्कल्पमस्तु या आत्मदा बलदा यस्य विश्व उपासते प्रथिशय्यस्य देवाः यस्य छायामृतय्यस्य मृत्युः कस्मै देवाय हविषा विदेम तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सु यवोषधीश यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे
मनः शिवसङ्कल्पमस्तु गन्धद्वारान्दुराधर्षा नित्यपुष्टाङ्करीशिनीम् ईश्वरीगुं सर्वभूतानां तामियोपह्वये श्रियं तन्मे मनः शिवसङ्कल्पमस्तु नमकञ्चमकञ्चैव पुरुषोक्तञ्च यद्विदुः महादेवञ्च तत्तुल्यं तन्मे मनः शिवसङ्कल्पमस्तु य इदगुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनः शिवसङ्कल्पमस्तु ॐ नमो भगवते रुद्राय शिवसङ्कल्पगुं हृदयाय नमः सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतैयच्च भव्यं वृतामृतत्वस्येषाणः यदन्नेनातिरोहति एतावानस्य महिमा अतो ज्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्ववदयत्पुरुषः पादोऽस्येह भवात्मनः ततो विश्वङ्गक्रामत् शासनानशने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वत वसन्तो अस्यासीराज्यं ग्रीष्मयद्मः शरद्दविः सप्तास्यासन् परिदयः त्रिस्सप्तसमिधः कृताः देवायज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तैयज्ञं बरीषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्तां साध्या ऋषयश्च ये तस्मादिज्ञाः सर्वहुतः संवृतं वृषराज्यं पशुगुस्तागुश्चक्रे वायुव्यान् आरण्यान् ग्राम्याश्च ये तस्मादिज्ञाः सर्वहुतः वृषः सामानि जज्ञरे छन्दागुं च जज्ञरे तस्मात् यजुस्तस्मादजायत तस्मादस्वा अजायन्ताम् एके चोभयादतः गावो हयज्ञरे तस्माज्जाता अजावयः यत्पुरुषं यददुः कथिताव्यकल्पयन् मुखं खिमस्य कौ बाहु कावूरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य यद्वैस्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्तत पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमदा जहारां चक्रप्रविद्वान् प्रदिशश्च तस्रः तमेवं विद्वानमृतैः भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः ॐ नमो भगवते रुद्राय पुरुषसूक्तगुं शिरसे स्वाहा अद्भ्यः सम्भूतपृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्ठा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतैः भवति नान्यः पन्था विद्यते यनायां प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमोर्जाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात्
तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्यात्तम् इष्टं मनीषाणाम् अमुं मनीषाणां सर्वं मनीषाणाम् ओं नमो भगवते रुद्राय उत्तरनारायणगुंसिकायै वषटो आशुस्सिसानो वृषभो न युध्मो घनाघनः क्षोभनशर्षणीनां सङ्क्रन्दनो निमिष एकवीरस्य तगुंसेन अजयश्चाकमिन्द्रः सङ्क्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुश्यवनेन दृष्णुना तदिन्द्रेण जयतसः सहद्वैयुधो नरहिषु हस्तेन वृष्णा सहिषु हस्तैः सनिसङ्गिभिर्वसे सग्स्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टसि सोमपा बाहुस्यद्योर्ध्वधन्वा प्रतिहिताभिरस्ता बृहस्पते परिधीया रथेन रक्षोहा मित्रागुम् अपबाधमानः प्रपञ्चन् सेना प्रवृणो युधा जयन्नस्माकमेध्यवितारथानां गोत्रभिदं गोविदं वज्रबाहुं जयन्तमज्ञप्रमुणन्तमोजसा यमगुं स जाता अनुवीरयध्वमिन्द्रगुं सकायोऽनुसगुं रवध्वं बलविज्ञायस्तविरप्रवीरः सहस्वान् वाजी सह मानवग्रह अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्ररथमातिष्ठगोवितो अभिगोत्राणि सहसा गाहमानो दायो वीरस्य तमन्युरिन्द्रः दुश्यवनपृतनाषाढयुध्योऽस्माकगुं सेना अवतु प्रयुत्सु इन्द्र आशान्नेता बृहस्पतिर्दक्षिणा यज्ञपुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं सद्दवग्रं महामनसा भुवनच्चवानां घोषो देवानां जयतामुदस्तात् अस्माकमिन्द्रः समृतेषु द्वशेष्वस्माकय्या इषवस्ता जयन्तु अस्माकं वीरावुत्तरे भवन्तस्मानुदेवा अवताहवेषु उद्दर्शयमगवन्नायुधान्युः सत्तनां मामकानां महागुंसीम् उद्वृत्रहन् वाजिनान्युद्रथानां जयतामेतु घोषः उपप्रेतजयता नरस्थिरा वस्सन्तु बाहवः इन्द्रो वस्यर्म यच्चत्वना दृश्या यथा सताम् अवसृष्टा परापतशरव्ये ब्रह्म सगुंसिता गच्छामित्रान् प्रविशमैषां कञ्चनोच्छिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजावृतेनाभिवस्ताम् गुरोर्वर्यो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः यत्र बाणा सम्पतन्ति कुमारा विसिका इव इन्द्रो नस्तत्र वृत्रः विश्वाहा शर्म यच्छतु असुरा न जयन्तदप्रतिरदस्या प्रतिरदत्तं यदप्रतिरदं द्वितीयो होतान्वाहा प्रत्येव तेन यजमानो भ्रातृव्यां जयत्यधो अनभिजितमेवाभिजयति दशच्चं भवति दश अक्षरा विराट् विराजेमौ लोकौ विधृतावनयोर्लोकयोर्विधृत्या अधो दश अक्षरा विराडन्नं विराट् विराज्येवान्नाद्ये प्रतितिष्ठत्यस दिवव अन्तरिक्षमन्तरिक्षमिवाग्निद्रमाग्निद्रे ॐ नमो भगवते रुद्राय आशुस्सिशानो अप्रतिरथं कवचायहम् प्रतिपूरुषमेककपाला निर्वपत्येकमतिरिक्तय्यावन्तो गृह्यास्मस्तेभ्यः करमकरं पशो नागुं शर्माचि शर्म यजमानस्य शर्म मे यच्चैकयेव रुद्रो न द्वितीयाय तस्त आकुस्ते रुद्रपशुस्तञ्जुषस्त्वैषते रुद्रभागः सहस्रस्राम्बिकया चन्दुजस्वभेषजङ्गभेश्वाय पुरुषाय भेषजमदो अस्मभ्यं भेषजगुं सुभेषजय्यता सतीं सुखं मेषाय मेष्या अवाम्बरुद्रमदिमह्यवदेवं त्र्यम्बकम् यथा न श्रेयसकरद्यथा नो वस्य सकरद्यदा न पशुमतः करद्यदा नो व्यवसाययात्
त्रयम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो तिह्यवत तदन्वापिनाकहस्तकृत्तिवासा प्रतिपूरुषमेककपालान्निर्वपति जाता एव प्रजा रुद्रान्निरवधयते एकमतिरिक्तं जनिष्यमाना एव प्रजा रुद्रान्निरवधयते एककपाला भवन्ति एकधैव रुद्रन्निर्वधयते नाभिघारयति यदभिघारयेतु अन्तरवचारिणगुं रुद्रं कुर्यात् एकोल्मुखेन यन्ति तद्धि रुद्रस्य भागधेयम् इमान् दिशयन्ति एषा वै रुद्रस्य दिक् स्वायामेव दिशि रुद्रं निर्वधयते रुद्रो वा अपसुखाय आहुत्यै नातिष्ठताम् असौ ते पशुरिति निर्दिशेद्यन्विष्यात् यमेव द्वेष्ठीं तमस्मै पशुन्निर्दिशति यदि न द्विष्यात् आकुस्ते पशुरिति ब्रूयात् न ग्राम्यान् पशून् हिनस्ति नारण्यान् चतुष्पथे जुहोति एष वा अग्नीनां पड्बीषो नाम अग्निवत्येव जुहोति मध्यमेन पर्णेन जुहोति सृग्वेष अथो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रं निर्वधयते एष ते रुद्रभागः सहस्रस्राम्बिकयेत्याह शरद्वा अस्याम्बिका स्वसां तया वा एष हिनस्तिं यगुं हिनस्तिं तयैवैनगुं सह शमयति भेषजङ्गव इत्याहं यावन्त एव ग्राम्याः पशवः तेभ्यो भेषजं करोति अवाम्बरुद्रमतिमहेत्याहम् आशिषमेवैतामाशास्ते त्रयम्बकयजामह इत्याहं मृत्योर्मुक्षीयमामृतादिति वा वै तदाहम् उत्किरन्ते भगस्य लीप्सन्ते मूते कृत्वा सजन्ते यदा जनय्यते वसङ्करोति तादृगेव ततो एष ते रुद्रबाह इत्याह निरवत्यै अप्रतीक्षमायन्ति अपः परिषिञ्चति रुद्रस्यान्तरहित्यै प्रवायेते अस्मान् लोकाच्यवन्ते ये त्रयम्बकैश्चरन्ति आदित्यं चरुं पुनरेत्यनिर्वपति यं वा अदितिः अस्यामेव प्रतितिष्ठन्ति बिभ्रात् बृहत् पिबतु सौम्यं मद्वायुर्ददद्यज्ञपतावविहृतं वातजूतो यो अभिरक्षतित्मना प्रजापुपोष पुरुधा विराजति ॐ नमो भगवते रुद्राय प्रतिपूरुषं बिभ्राडिति नेत्रत्रयाय वौषट् त्वमग्ने रुद्रो असुरो महो देवस्त्वगुं सिद्धो मारुतं पृक्षयीषिषे त्वं वातैररुणैर्यासि शङ्गयस्त्वं पूषा विदधपाशिनुत्मनाम् आवो राजानमध्वरस्य रुद्रगुं होतारगुं सत्ययुजगुं रोदस्योः अग्निं पुरातनयत्नो रचित्ताद्धिरण्यरूपमनसिमवसे कृणुध्वम् अग्निं पुरातनयत्नो रचित्ताद्धिरण्यरूपमवसे कृणुध्वम् अग्निर्होतानि ससादाय जीयानुपस्थे मातुः सुरबाहुलोके युवा कविपुरनिष्ठरुता वा दत्ता कृष्णीनामुतमद्य युद्धः साध्वीमकर्देववेतिन्नो अद्य यज्ञस्य जिह्वामविधामगुह्याम् स आयुरागासुरभिर्वसानो भद्रामकर्देवहूतिन्नो अद्याम् अक्रन्ददग्निस्तनयेन्निवद्योः क्षामारेरिहद्विरुदः समञ्जन्नम् सद्यो जज्ञानो विहिमिद्दो अख्यदा रोदसी भानुना भात्यन्तः त्वेव सूनिपूर्वनीकहोतर्दोषावस्तोरेरिरे यज्ञियासः क्षामेव विश्वा भुवनानि यस्मिन् सगुं सौभगानि ददिरे पावके तुभ्यन्त अङ्गिरस्तमविश्वा सुक्षितय पृथक् अग्ने कामाय ये मिरे अस्यामतं कामग्ने तवोत्यस्यामरयुगुं रयुवः सुवीरम्
अस्यामवाजमभिवाजयन्तोऽस्यामद्युम्नमजराजरन्ते श्रेष्ठय्यविष्टभारताग्नेद्युमन्तमाभरां वसो पुरुस्पृहगुं रयिं सस्वितानस्तन्यतो रोचनस्ता अजरेभिर्नणदद्भिर्यविष्टः यः पावकः पुरुतमः पुरूणि पृदूण्यग्निरनुयाति वर्वन्नो आयुष्टे विश्वतो दददयमग्निर्वरेण्यः पुनस्ते प्राण आयति परायक्ष्वगुं सुवामिते आयुर्द अग्ने हविषोषुषाणो घृतप्रतीको घृतयो निरेधि घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षितादिमम् तस्मै ते प्रतिहर्यते जातवेदो विचर्षणीम् अग्ने जनामि सुष्ठितिं देवस्वरि प्रथमं जज्ञे अग्निरस्मद्वितीयं परिजातवेदाः देवस्वरि प्रथमं जज्ञे अग्निरस्मद्वितीयं परिजातवेदाः तृतीयमप्सुर्मणा अजस्रमिन्दानयेनञ्जरते स्वादीः शुचिपावकवन्द्योऽग्ने बृहद्विरोचसे त्वं घृतेभिराहुतः दृशानो रुक्मवृव्यावद्यौ दुर्मर्षमायुश्रिये रुचानः अग्निरमृतौ अभवद्वयोभिर्यदेनन्द्यौरजनयः सुरेताः आयदिशे नृपतिं तेज आनुःसुशिरेतो निषिक्तं द्यौरभीके अग्निश्चर्दमणवध्यै युवानग्स्वादयन् जनयः सोदयच्च स तेजेयसा मनसा त्वोत उत शिक्षस्वपत्यस्य शिक्षोः अग्ने रायो नृतमस्य प्रभूतौ भूयामते सुष्ठुतयश्च वस्वः अग्ने सहन्तमामरद्युम्नस्य प्रासहारयिं विश्वायच्चर्षणीरभ्यासा वाजेषु सा सहतो तमग्ने पृतना सह गुं रयिगुं सहस्व आभरां त्वगुं हि सत्यो अद्भुतो दाता वाजस्य गोमतः वक्षान्नाय वशान्नाय सोमपृष्ठाय मेधसे सोमैर्विधेयमाग्नये वद्माहि सोणो अस्यद्मसद्वा चक्रे अग्निर्जनुषाज्यमान्नं सत्वन्नवोर्जसनवोर्जन्धाराजेवजेर्वृक्षेक्षेष्यन्तः अग्न आयोगं शिपवश आसुवोर्जमि सञ्चनः आरे बाधस्वदुच्छुणाम् अग्ने पवस्वस्वप अस्मे वच्छस्सु वीर्यं ददत्पोषगुं रयिं मयीम् अग्ने पावकरोचिषा मन्द्रया देवजिह्वयाम् आदेवान् वक्षियक्षिषां सनः पावकदीदिवोऽग्ने देवागुम् इहावहाम् उपयज्ञगुं हविश्चनः अग्निः शुचिव्रततमः शुचिर्विप्रः शुचिकविः शुचिरोचत आहुतः उदग्ने शुचयस्तव शुक्राभ्राजन्तयीरते तव ज्योतिगुष्यच्चयः त्वमग्ने रुद्रो असुरो महो दिवः त्वगुं सद्दो मारुतं पृक्षयीषिषे त्वं वातैररुणैर्यासि सङ्गयः त्वं पूषा विदतः पाशिनुत्मनां देवा देवेषु श्रयध्वं प्रथमा द्वितीयेषु श्रयध्वं द्वितीयास्तृतीयेषु श्रयध्वं तृतीयाश्चतुर्देषु श्रयध्वं चतुर्धा पञ्चमेषु श्रयध्वं पञ्चमा षष्ठेषु श्रयध्वं षष्ठा सप्तमेषु श्रयध्वं सप्तमा अष्टमेषु श्रयध्वं अष्टमा नवमेषु श्रयध्वं नवमा दशमेषु श्रयध्वं दशमा एकादशेषु श्रयध्वं एकादशा द्वादशेषु श्रयध्वं द्वादशास्त्रयोदशेषु श्रयध्वं त्रयोदशाश्चतुर्दशेषु श्रयध्वं चतुर्दशा पञ्चदशेषु श्रयध्वं पञ्चदशा षोडशेषु श्रयध्वं षोडशा सप्तदशेषु श्रयध्वं सप्तदशा अष्टादशेषु श्रयध्वं अष्टादशा एकान्नविगुंसेषु श्रयध्वं एकान्नविगुंसेषु श्रयध्वं एकान्नविगुंसा विगुंसेषु श्रयध्वं विगुंसा एकविगुंसेषु श्रयध्वं एकविगुंसा द्वाविगुंसेषु श्रयध्वं द्वाविगुंसा त्रयोविगुंसेषु श्रयध्वं त्रयोविगुंसाश्चतुर्विगुंसेषु श्रयध्वं चतुर्विगुंसा पञ्चविगुंसेषु श्रयध्वं
पञ्चविगुंसा षड्विगुंसेसस्रेद्वं षड्विगुंसा सप्तविगुंसेसस्रेद्वं सप्तविगुंसा अष्टाविगुंसेसस्रेद्वं अष्टाविगुंसा एकान्नत्रिगुंसेसस्रेद्वं एकान्नत्रिगुंसास्त्रिगुंसेसस्रेद्वं त्रिगुंसा एकत्रिगुंसेसस्रेद्वं एकत्रिगुंसा द्वात्रिगुंसेसस्रेद्वं द्वास्त्रिगुंसास्त्रयस्त्रिगुंसेसस्रेद्वं देवास्त्रिरेकादशास्त्रिस्त्रयस्त्रिगुंसाः उत्तरे भवताम् उत्तरवत्मानवुत्तरसत्त्वानः यत्कामयदं जुहोमि तन्मे समृध्यतां वयग्स्यामपतयो रयीणाम् ॐ भूर्भुवस्वस्व स्वाहा ॐ नमो भगवते रुद्राय त्वमग्ने शतरुद्रेयम् इति अस्त्राय पटो ॐ भूर्भुवस्सुवरोमिति दिग्बन्धः ॐ हगुंसस्सुषिषद्वसुरन्तरिक्षसद्दोता वेदिशदतिर्दुरो न सतु नुषद्वरसदुसब्जोमसदब्जागोजारुतजा अद्रिजारुतं बृहतु प्रतद्विष्णुस्तवते वीर्यायां मृगो न भीमकुचरो गिरिष्टाः यस्योरुषस्त्रिषु विक्रमणेषु अधिक्षियन्ति भुवनानि विश्वां त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मक्षीयमामृतात् तस्सवितुर्वृणीमहे वयं देवस्य भोजनं श्रेष्ठगुं सर्वधातमं तुरम्भगस्य धीमहि विष्णुर्योनिं कल्पयतु त्वष्टारूपाणि विगुंसतु आशिञ्चतु प्रजापतिः धाता गर्भं ददातु ते ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधारपृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेमाम् उरसा नमः यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषाभिधेमाम् शिरसा नमः ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुसो वेन आवहम् सबुद्निजा उपमा अस्य विष्टाः सतश्च योनिमसतश्च विवहाम् दृष्ट्या नमः महेध्यौ पृथिवी च न येमै यज्ञं मिमिक्षताम् पिपृतान्नो भरीमभिः मनसा नमः उपस्वासय पृथिवीमुतध्यां पुरुत्रा ते मनुतां विष्टितं जगतो सदुन्दुभे सजोरिन्द्रेण देवैर्दोराद्दवीयो अपसेदशत्रूणो वचसा नमः अग्नेनय सुपथाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोध्यस्मज्जुहुरानमेनो भूयिष्ठान्ते नमभक्तिं विधेमां पद्या नमः याते अग्ने रुद्रयातनोस्तया न पाहि तस्यास्ते स्वाहा याते अग्नेयासया रजासया हरासया तनोर्वर्शिष्टा गह्वरेष्टोग्रं वचो अपावधेन् त्वेषं वचो अपावदे गुस्वाहां कराभ्यां नमः ॐ यमै यमप्रस्तरमाहि सेदाङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्रा कविशस्तावहं त्वेनाराजन् हविषामादयस्वां करणाभ्यां नमः वरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां करणाभ्यां प्रणामोष्टाङ्ग उच्यते ॐ शान्तिः शान्तिः शान्तिः।